27வது दशकम् अमृतमदनं मेट्टु कल्यतां रागम् दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रं काक्षान्तिस्त्वतितरदेवदां सजानां शापेन प्रतितजरेत निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्या कमलजमेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यै स्तुतमहिमाचिरं तदानीं प्रादुष्यन् वरदपुरः परेण दाम्ना हे देवादिति च कुलैर्विदाय सन्तिं पीयूषं परिमततेति पर्यशास्त्वम् सन्तानं कृतवति दानवैसुरौगे मन्तानं नयति मदेन मन्तरात्रिं पृष्ठेऽस्मिन् बदरमिवोद्वहन् गकेन्द्रे सत्यस्त्वं विनिहितवान् पयोदौ आदाय धृतमत वासुकीं वरद्रां पातोदौ विनिहित सर्वबीजजाले प्रारब्धे मतनविदौ सुरासुरैस्तैः व्याजा त्वं भुजगमुखे करोऽसुरारीन् क्षुब्धात्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यतिततमेषु तत्प्रियैषी प्राणैषी कमटतनुं कठोरपृष्ठाम् वज्राति स्थिरतरकर्परेण विष्णु विस्तारात् परिगतलक्षयोजनेन अम्बोदे गुहरगतेन वश्मना त्वं निर्मग्नं क्षितिधरनाथमुन्निनेत उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेतोर्दृढमिह सम्मदेन सर्वे आविश्य त्वितयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न विवृतस्तान् उद्दाम भ्रमणजवोन्नमद्गिरीन्द्रन्यस्तैकस्थिरतर हस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादय प्रमोदात् उद्भ्रान्तानुनुवुर्रुपात पुष्पवर्षाः दैत्यौगे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्या तव किल देववारिवाहाः प्रावर्षन्नमरगणान् दैत्यसङ्गान् उद्भ्राम्यद्बहुतिमि नक्रचक्रवाले तत्राब्धौ चिरमतितेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।